श्रीगणेशाय नमः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्तभूतानामादिभूताय बुभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानुशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्यकं परायणं स्तुवन्तः कं कमर्चन्ताः प्राप्नुयुर्मानवाः शुभन् ओ धर्माः सर्वधर्माणां भवतः परमो मताः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः शरतो स्थितः तमेव चाश्रयन्नित्यं भक्ता पुरुषं व्ययं ध्यायन् स्तुवन्नमस्तस्रो यजमानसमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मणं सर्वकर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महतभूतं सर्वभूतभवोद्भवं शेषमे सर्वधर्माणां धर्मोऽधिगतमो मताः तद्भक्त्या पुण्डरीकाक्षं स्तवरचन्दराः सदा परमो यो महत्तेजः परमो यो महत्तपः परमो यो महद्ब्रह्म परमो यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो उभयः स्थिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे कस्मिंश्च यान्ति पुनरेव विवक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनाः वृषभिः परिहितानि तानि वक्ष्यामि भूतये पुरुषिरनान्मां सहस्रस्य वेदव्यासो महामुनिः स्कन्दोऽनुष्टपतथा देवो भगवान् देवकिसतः ॐ विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपं दैत्यान्तं नमामि पुरुषोत्तमम्। श्रीवेदव्यास उवाच ॐ अस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमालामन्त्रस्य श्रीभगवान् वेदव्यास ऋषिः अनुष्टुपचन्दः श्रीकृष्णः परमात्मा देवता अमृतांशद्भो भानुरिति विजं देवकीनन्दनः सृष्टेति शक्तिः सामगाः सामेति हृदयं शङ्खवृन्दन्दकी चक्रिदिकीलकं शङ्करधन्वा गदाधरैत्यस्त्रम् अथङ्गपाणिरक्षभेदकवचम् उद्भवाः क्षोभणो देवहिति परमो मन्त्रः श्रीमहाविष्णुवृत्त्यर्थे श्रीविष्णुरदिव्यसहस्रनाम जपे विनियोगः अथन्यासः ॐ शिरसि वेदव्यासऋषये नमः मुखे अनुष्टुपछन्दसे नमः हृदि श्रीकृष्णपरमात्मा देवतायै नमः गुह्ये अमृतांशुद्भो भानुरिति बीजाय नमः पादयोर्देवकीनन्दनः पृष्ठेति शक्तये नमः सर्वाङ्गे शङ्खवृन्दकी चक्रेदिकीलकाय नमः रसम्पुटे मम श्रीकृष्णवृत्त्यर्थे जपे विनियोगाय नमः इति ऋषादिन्यासः अथ करन्यासः ॐ विश्वं विष्णुर्वषट्कार नित्यङ्गुष्ठाभ्यां नमः अमृतांशुद्भो भानुरिति तर्जनीभ्यां नमः ब्रह्मणो ब्रह्मकुतब्रह्मेति मध्यमाभ्यां नमः सुवर्णबिन्दुरक्षभ्ये च नामिकाभ्यां नमः निमिषो निमिषः स्रग्वेदी कनिष्ठिकाभ्यां नमः युधङ्गपाणिरक्षभ्यो इति करतलकरपृष्ठाभ्यां नमः इति करन्यासः अथ षड्गन्यासः ॐ विश्वं विष्णुर्वषट्कारो इति हृदयाय नमः अमृतांशुद्भो भानुरिति शिरसे स्वाहा ब्रह्मणो ब्रह्मकुतब्रह्मेति शिखायै वषट सुवर्णबिन्दुरक्षभ्य इति कवचाय होम निमिषो निमिषः स्रग्वेति नेत्रत्राय वैषट अथाङ्गपाणिरक्षभ्यस्त्राय पट इति षड्गन्यासः अथ ध्यानं श्रीकृष्णवृत्त्यर्थं श्रीविष्णुरदिव्यसहस्रनामजपमोहं करिष्येति सङ्कल्पः सर्वपापक्षयार्थे श्रीपुरुषोत्तमाराधनेन जपे विनियोगः ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिवेग्यामुनगमं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं इति ध्यानम्। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो
भूतभव्य भूतप्रभुः भूतकृतभूता भावो भूतात्मा भूतभावनाः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रो नौशर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः साणूर भूतारधिनिरधिरव्ययः शम्भो भावनो भर्ता प्रभोः रघुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्करेक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मुनुस्पष्टा स्तविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रबुधस्त्रीककुब्धं पवित्रं मङ्गलं परमम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः महासंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरचितः वृषाकपीरमेयात्मा सर्वयोगो विनीः श्रुतः वसर्वसमनः सत्त्वं समात्मा समिधाः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रूर्भीष्मयोनिः शुचिश्रवः अमृताः शाश्वताः साणूरवरारोः महातपः सर्वगाः सर्ववेदाः पुनर्विश्वक्सेनो जनार्दनः वेदो वेदविदभङ्गो वेदाङ्गो वेदविदकविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्युगः चतुर्भण्ट्रश्च चतुर्भुजः राज्येश्वरभोजनं भोक्ता सहिष्णुरजगदादिशः अनघो विषयो चेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशिर्मुखः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो भूतात्मा देवो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महत्साहो महापदः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः नदिरदेशबभुः श्रीमान् मेयात्मा महाद्रिदृक् महिषवासो महिभर्ता श्रीनिवासः सुतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः मरुचिरतमनो हंसः सुपूर्णभुजगोत्तमः हिरण्यनामः सुतपाः पद्मनाभः प्रजापतिः अमृद्युः सर्वदृक् सिंहः सन्धाता सन्धिमानः स्त्रीरः अजो दुर्भर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारतिः अग्रणीरगामणिः श्रीमान् नायो नेता सभिर्णः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहिंसवर्तको बन्धिरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सतगुरुतः साधुर्जनहुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो दुतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रेश्चन्द्राशिर्भास्करदुतिः अमृतांशुद्भो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः हेतुः सत्यधर्मपराक्रमः भूतभविभवन्नाथः पवनः कवनो नरः कामः कामकृतकान्तः कामः कामकृतः प्रभुः युगादिकृत्युर्गावर्तो नैकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रजितन्तजित इष्टो विशिष्टः शिश्रेष्ठः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महिधरः
अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठाननप्रमोत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो वनुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरीर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरवृत महद्धिरा वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्वो भीमः समयज्ञो हरिभिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिं जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महिधरो महाभागो वेगवान् विदशनः उद्भवः क्षोभणो देवः श्रीकर्पः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परद्भिः परमस्पष्टस्तुष्टपुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदाः प्रणवाः पृथुवः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो भीष्मदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजं वयम् अर्थनतो महाकोशो महाभोगो महाधनः निर्विण्णः स्तविष्टो भूरधर्मयुगो महामकः नक्षत्रनेमीलनक्षत्री क्षमः क्षामः समीहनः यज्ञविज्जो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरथ मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वपशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सद सत्क्षरमक्षरम् अभिज्ञाता सहस्राशिरविधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृतगुरुः उत्तरो गोपतिरगोपदा ज्ञानगम्यः पुरातनः शरीर युधभृतभोक्ता कपीन्द्रो भूरदक्षिणः सोमुखो मृतपाः सोमः पुरुषितपुरुषोत्तमः विनयो जयः सत्यसन्धो दशरः यात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो वितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्ह स्वाभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः तद्धर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कन्नगाङ्गधी गुह्यो गभीरो गहनो गुप्तशक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणो च्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुरगतिसत्तमः सुधन्वाखण्डबर्धुर्दारुणो द्रविणप्रदः सर्वदिवस्पृक सर्वदृक्व्यासो वाचस्पतिरयोनिजः दशाम सामगाः सामनिर्वाणं भेषजं विशक सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिरकोपदा वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षिप्ताक्षेमकृच्छीवः श्रीपत सवक्षः श्रीवासः श्रीपतिः श्रीमन्ताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमानलोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिरज्योतिर्गणेश्वरः विजयितात्मा विधेयात्मा तत्कीर्तिचिह्नसंशयः उदीर्णः सर्वतश्चक्षुर निशः शाश्वतस्थिरः भूषजो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः
कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीपान्तः कृतागमः अनिरदेशवपुरविश्वरवीरोऽनन्तो धनञ्जयः ब्रह्मणो ब्रह्मकृतब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृतिर्महायज्मा महायज्ञो महाभिः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पुरजिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तिरकरो वसुरेखा वसुव्रतः वसुवृतो वासुदेवो वसर्वसमनाहविः सद्गतिः सद्गतिः सत्ता सद्गतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सूर्यामूनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पतो दृक्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सवाः किं यत् तत्पदमनुत्तमम लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरङ्गाशदनाङ्गती वीरः विषमाः शून्यो धृताशिरचलशल अमानि मानदो मान्यलोकस्वामी त्रिलोकधृक त्वमेधा मेधजो धन्यः सप्तमेधाधराधरः तेजो वृषो दतिधरः सर्वशस्त्रभृताम्बरः व्यग्रहो निग्रहो वैग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्च चतुर्व्यूहश्च चतुर्गतिः चतुरात्मा चतुर्भावश्च चतुर्वेदविलेखपात समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमाः दुर्लभो दुर्गमो दुर्गो दुरावासो शुभाङ्गो रूपसारङ्गः ततन्तु वर्धनाः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवाः सुन्दराः सुन्दोरत्वाः सुलोचनः अर्को वाचसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुवृक्षभ्यः सर्ववाकीश्वरेश्वरः महारथो महाकर्तो महाभूतो महानिधिः कुमदाः कुन्दराः कुन्दः पर्जन्यः पावनो नीलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुतापनाः नक्रोन्धो दुम्बरो स्वत्तशाणुरान्धरनिषुधनः सहस्रार्चिः सप्तजीवः सप्तैदः सप्तवाहनः अमूर्तिर्नवचिन्तो भयकृतभयनाशनः अण्डुलबृहतकुशः स्थूलो गुणवृन्दिर्गुणो महान् अधृतः स्वधृतः स्वास्यः स्वाङ्गशो वंशवर्धनः भारकृत अधीतो योगी योगिशः सर्वकामदाः आश्रमः श्रवणाः श्यामः सुपूर्णो वायुवाहनाः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराधितः सर्वसुहो नियन्तः नियमो यमः सत्त्ववान् सात्विकाः सत्यः सत्यधर्मपरायणाः अभिप्रायः प्रियार्होर्ः प्रियकृतप्रीतिवर्धनाः विहाय सकतिरज्योतिः सुरुचिरहुतभुग्विभुः रविरविरोचनः सूर्यः सविता रविलोचनाः अनन्तो भोक्ता सुखदो नैकजो कृशः निर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरवयः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिमुख स्वस्ति दक्षिणः आवृत्रः कुण्डलीचक्रे विक्रमीव्रजितशासनाः शब्दादिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो विदभयः पुण्यश्रवणकीर्तनाः उत्तारणो दुष्कृतिः पुण्यो दुष्स्वप्ननाशनाः वीरः रक्षणाः सन्तो जीवनाः परिवस्थितः अनन्तरूपोऽनन्तश्रीजित्तमन्युर्भयापः चतुरस्रो गभीरात्मा विदेशो व्यादेशो विदिशः अनादिरभूर्भुवो लक्ष्मीः सुवीरो ऋषिराङ्गदः जननो जनजन्मादिरभीमो भीमपराक्रमः अधारनिलयो धाता पुष्पः सदा प्रजागरः
ऊर्ध्वगाः सत्पदाचारः प्राणदाः प्रणवाः वणाः प्रमाणं प्राणनिलयः प्राणभूत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मजन्ममृत्युजरारिकः भूर्भुवः स्वस्तरुस्तारः सपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृदो यज्ञकृतो यज्ञी यज्ञभुगो यज्ञसाधनः यज्ञान्तिकृतो यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देविकनन्दनः स्रष्टा क्षतीशः पापनाशनः शङ्खबृन्दन्दकी चक्री शङ्करन्वाकदाधरः अथाङ्गपाणिरक्षभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमो इतीदं कीर्तनीयस्य केशवस्य महात्मनः नान्मां सहस्रं दिव्यानामशेषेण प्रकृतितं य इदं शृणुयान्नित्यं यशापि परिकीर्तयेत नाशुभं प्राप्नुयात् कुञ्चित् सौमित्रेव च मानवाः वेदान्तको ब्राह्मणः साधक्षत्रियो विजयी भवेत् वैशोधनसमृद्धः साधक्षुद्रः सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी साधकमाप्नुयात् कामानुवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजां भक्तिमानो यः सर्वतथाय शुचिस्तगतमानसाः सहस्रं वासुदेवस्य नान्मामेत प्रक्षिप्तयेत यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तममो न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवद्रोगोदतिमानबलरूपगुणन्वितः रोगात् मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयानमुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गणतिरदशो पुरुषः पुरुषोत्तमो सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मरुतो वासुदेव परायणः सर्व विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्युजराव्याधिभयं नैवोपजायते इमं स्तवं धियानः श्रद्धाभक्तिसमन्विताः युजेतात्मा सुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः स चन्द्रकरनक्षत्राखं दिशो भूर्महो दधीः वासुदेवस्य वीर्येण विद्रोधानि महात्मनः स सुरासुरगन्धर्व स यक्षोरगराक्षसं जगद्वेषे वर्तते इदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिं सत्त्वं तेजोबलं धृति वासुदेवात्मकान्युः क्षेत्रक्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य प्रभुरजगः विषयाः पीतरो देवा महाभूतानि धातवाः जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं निविद्यः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्दैच्छत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रवाप्यं भजन्ति ये पुष्कराक्षं नो ते यान्ति पराभुवम् अर्जुनुवाच पद्मभद्रो विशालाक्ष पद्मनाभो सुरोत्तमो भक्तानामनुरक्तानां त्राता भुवो जनार्दनो श्रीभगवानुवाच यो मां रामशस्त्रेण होतुमिच्छति पाण्डवसोऽहमेकेन श्लोकेन सुत एव न संशयाः नमो स्तवनन्दाय सहस्रमूर्तये सहस्रपादशिशिररूपाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः नमः कमलनाभाय नमस्ते जलशाये नमस्ते केशवानन्त वासुदेवो नमोऽस्तुते वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेवो नमोऽस्तुते नमो ब्रह्मणदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः
आकाशत्पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं कथि गच्छति एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः उपदं तं द्विजानीया दो गोविन्दरहितागमम् सर्ववेदेषु यत् पुण्यं सर्वतीर्थेषु यत्फलं सोमाप्नोति स्तुत्वा देवं जनार्दनं यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेकालं वाक्यं सर्वं विपोहति दह्यन्तेर्भवस्तस्य सौम्यः सर्वे सदाग्रहा विलीयन्ति च पापानि स्तवे यस्मिन् प्रकृतिते येन ध्यातः श्रुतो येन येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुराः सर्वे समर्जिता इह लोके परे वापि न भयं विद्यते क्वचित् नान्मां सहस्रं जुरिते द्वादशं मम सन्निधौ प्रनिर्दहति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थ ध्यात्वा मनसि केशवं पठेन्नाम सहस्रं तु गवाकोटिफलं लभेत शिवालये पठन्नित्यं तुलसीवनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वं विनश्यति विलयं यान्ति पापानि शान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं सुगच्छति इति श्रीमन्महाभारते शतसाहस्र्यां संहिताया वैयासिके मानुशासनिके पर्वणि दानधर्मेषु भीष्मयुधिष्ठिरसंवादे श्रीविष्णुरदिव्यसहस्रनामस्तोत्रं सम्पूर्णम्।